तस्मात् विराटजायत विराजो अधिपूरुषः स जातो अत्यरिच्यत पश्चात् भूमिमथो पुरः यत्पुरुषेण हविषा देवा यज्ञमतन्वत वसन्तो अस्यासो देव्योऽभिषक अभिगुश्च सर्वान् ब्रह्मयन् सर्वाश्च यातु धान्यः असो यस्ताम्रो अरुण उदबभ्रुस्तु मङ्गलः ये चेमाहुं रुद्रा अभितो दिक्षु श्रितास्सहस्र सौवैशाकुम्भेन धीमहि असो व्योगसर्पति नीलग्रीवो विलोहितः धनुक्कभर्तिनो विशल्यो भाणवाकुम्भुत अनेशन्नस्येषव आपुरस्य निषङ्गतिः या ते हेतिर्मेढुष्टमहस्ते बभूवते तनोहि तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुजा नमस्ते अश्वायुधाय नाथताय कृष्णवे भगवन् विश्वेश्वराय महादेवाय त्र्यंबकाय त्रिपुरांतकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकंठाय मृत्युंजयाय सर्वेश्वराय सदाशिवाय श्रीमन् महादेवाय नमः। नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यंबकाय त्रिपुरांतकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकंठाय मृत्युंजयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। नमो हिरण्यवाहवे सेनान्ये दिशान्तपतये नमो नमो वृक्षेभ्यगण्डायो रुद्रावपश्चितः ये वृक्षेषु तस्मिञ्जरा नीलग्रीवविलोहितः ये गोदानामधिपतयो विशिखातकवर्तिनः ये अन्येषु विविध्यन्ति पात्रेषु गतो जनानः ये पथां परिरक्षय हैलप्रदा यव्युधाः ये दीर्घानि प्रचरन्ति स्वर्गावन्तो निसङ्गिनः य एकावन्तश्रभूयावन्तश्चरिशो रुद्रागस्थे एकावन्तहस्त्रियोजने वसन्वानि नमति नमो रुद्रेभ्यो ये पृथिव्या ये तरिष्ये ये प्रिये नामं संवापं वर्षमिमग्निवत्ते प्रोडशङ्कातीर्थदक्षिणादशं प्रतीतीर्थसमुतीतीर्थस्तेन विष्णोयश्वरी यस्ततोऽग्ने स्थितं लोके ददामि। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव वर्धनात् मृत्यो रुक्षेमामृतात् यो रुद्रो अग्नौ यो रुद्रो अग्नौ यो अप्रिय ओदधे यो रुद्रो विश्वाहुवनया विवेश तस्मै रुद्राय नमो अस्तु नमस्कृह्यर्विशुद्धङ्गायो विश्वक्षेत्रभेषजस्य यक्षामहेतो मनसाय रुद्रं नमोऽभ्यर्देवमग्रवस्य अयं मे हस्तो भगवानयं मे भगवत्रः अयं मे विश्वकेशयोऽयं शिवाभिवर्षणः ये ते सहस्रविशुद्वाधामस्यो प्रत्यायं तवे तान्यज्ञस्य मायया सर्वा ॐ प्राणानां वृद्धिरसि रुद्रो माविनान्तकः हीनानीनाप्यायस्व नमो भगवते रुद्राय विष्णवे मृत्युर्मे गाधीर् आयुर्वर्धनां सदाशिवो अन्नन्नलिन्द्यात् तद्व्रतं प्राणो वा अन्नं शरीरमन्नादं प्राणे शरीरं प्रतिष्ठितं शरीरे प्राणः प्रतिष्ठितः तदेतदन्नमन्ये प्रतिष्ठितं सयराध्वं मुखतोऽस्मान्नगुं प्रार्थ्यते एकत्वैवभ्यतोऽन्नगुं प्रार्थ्यं मध्यतोऽस्मान्नगुं प्रार्थ्यते एकत्वान्ततोऽन्नगुं प्रार्थ्यं अन्ततोऽस्मान्नगुं प्रार्थ्यते य एवं वेद यदि मानुषीः समाज्ञाः अथ दैवीः तृप्तिरिति पृष्ठो बलमिति विद्यावान् भवति तन्मः इत्युपासीत महान् भवति तन्मः इत्युपासीत
मानवान् भवति इमालोकान् धर्मायुगासीत् संजयन्ति स्मै